नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 19 सर्गः। करक्रोधः। तां तथा पतितां दृष्ट्वा विरूपां शोणितोक्षितां भगिनीं क्रोधसन्तप्तः करः पप्रच्छ राक्षसीम् उत्तिष्ठ तावदाख्याहि प्रमोहं जगि सम्भ्रमं व्यक्तमाख्याहि केन त्वम् एवं रूपा विरूपितां ककृष्णसर्पमासीनम् आशीविषमनागसं दुदद्यभिसमापन्नम् अङ्गुल्यग्रेण लीलयां कक्कालपाशमासज्य कण्ठे मोहान्न बुध्यते यस्त्वामद्य समासाद्य पीतवान् विषमुत्तमं बलविक्रमसम्पन्ना कामगा कामरूपिणी इमामवस्थां नीता त्वं केनान्तकसमागतां देवगन्धर्वभूतानां ऋषीणां च महात्मनां कोऽयमेवं विरूपां त्वां महावीर्यच्चकारः न हि पश्याम्यहं लोके यः कुर्यान् मम विप्रियम् अन्तरेण सहस्राक्षं महेन्द्रं पाकशासनम् अद्याहं मार्गणै प्राणान् आदास्ये जीवितान्तकैः सलिले क्षीरमासक्तं निष्पिबन्निव सारसः निहतस्य मया सङ्ख्ये शरसङ्कृतमर्मणः सपेनं रुधिरं रक्तं मेदिनी कस्य पास्यति कस्य पत्ररता कायाद् मांसमुत्कृत्य सङ्गताः प्रहृष्टा भक्षयिष्यन्ति निहतस्य मया रणे तं न देवा न गन्धर्वाः न पिशाचा न राक्षसाः मयापकृष्टं कृपणं शक्तास्त्रोदुमिहाहवे उपलभ्य शनैः संज्ञां तं मे शंसितुमर्हसि येन त्वं दुर्विनीतेन वने विक्रम्य निर्जिता इति भ्रातुर्वच श्रुत्वा क्रुद्धस्य च विशेषतः ततः शूर्पणखा वाक्यं सबाष्पमिदमब्रवीत् तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलं पुण्डरीकविशालाक्षं क्षीरकृष्णाजिनाम्बरौ फलमूलाशनौ दान्तौ तापसौ धर्मचारिणौ पुत्रौ दशरथस्यास्तां भ्रातरौ रामलक्ष्मणौ गन्धर्वराजप्रतिमौ पार्थिवौ व्यञ्जनान्वितौ देवौ वा मानुषौ वातौ न तर्कयितुमुत्सहे तरुणीरूपसम्पन्ना सर्वाभरणभूषिता दृष्टा तत्र मया नारी तयोर्मध्ये सुमध्यमां ताप्यामुपाप्यां सम्भूय प्रमदामधिकृत्यताम् इमाम् अवस्थां नीताहं यथा नाता सती तथा तस्यासान् ऋजुवृत्त्याः तयोच्च हतयोरहं सपेनं पातुमिच्छामि रुधिरं रणमूर्धनि एष मे प्रथमः कामः कृतस्तादत्वया भवेत् तस्यास्तयोच्च रुधिरं बिभेयमहमाहवे इति तस्यां ब्रुवाणायां 14 महाबलान् व्याधिदेशकरक्रुद्धः राक्षसानन्तकोपमान् मानुषौ शस्त्रसम्पन्नौ क्षीरकृष्णाजिनाम्बरं प्रविष्टौ दण्डकारण्यं घोरं प्रमदया सह तौ हत्वा तां च दुर्वृत्ताम् उपावर्तितुमर्हत इयं च रुधिरं तेषां भगिनी मम पास्यति मनोरथोऽयमिष्टोऽस्यां भगिन्या मम राक्षसाः शीघ्रं सम्पाद्यतां गत्वा तौ प्रमथ्य स्वतेजसां युष्माभिर्निहतौ दृष्ट्वा तावुभौ भ्रातरौ रणे
इयं प्रकृष्टा मुदिता रुधिरं युधि पास्यति इति प्रतिसमादिष्टाः राक्षसास्ते 14 तत्र जग्मुस्तया सार्धं गणवातेरितायतां ततस्तु ते तं समुदग्रतेजसं तथापि तीक्ष्णप्रदरा निशाचराः दुरासदं दर्शयितुं न चासगन् वनद्विपादीप्तमिवाग्निमुत्थितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये 24 संहितायाम् आरण्यकाण्डे करग्रोधो नाम 19 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।